ओम उद्दीप्यसुजातवेदवघ्नृतमापसौगत्यमक्षमावह जीवनजिदिशोदिघा मानोहिगं दीर्जातवेदोगामस्वं जगदो अभिभ्रदग्न आगे श्रियामः प्रतिपादया सम्राजं विराजं च अभिश्रीव्याजनोगृहे लक्ष्मीराष्ट्रश्रियामुखे तयामासकं सृजामसि दीपस्थाने श्रीदीपमहालक्ष्मीदेव्यै नमः गन्धपुष्पाक्षतानि समर्पयामि। ओं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। ओं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। श्रीदीपमहालक्ष्मीदेव्यै नमः। गन्धपुष्पाक्षतानि समर्पयामि। ओम अर्चित प्रार्चित प्रीमेधासो अर्चित अर्चन्दभद्रगा उतपुरुण्डधृष्णाचित अर्चित प्रार्चित। ओम श्री दीपमहालक्ष्मीदेवी नमः। सकलोपचार पूजार्थे पुष्पाक्षतानि समर्पयामि। ओम उत्तिष्ठन्तु भूतपिशाचाः एते भौमभारकाः एतेषां विरोधेन ब्रह्मग्रहसमारभे। ओम मम उपात्त समस्त दुर्दक्षिण द्वारा श्री परमेश्वर बुद्धस्य श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते श्री महाविष्णुराज्ञा प्रवर्तमानस्य अद्य ब्रह्मणः द्विपरार्धे श्वेतवराहकल्पे वैवस्वतमनन्तरे कलियुगे प्रथमपादजम्बुद्वीपे भारतवर्षे वर्तखण्डे मेरुदक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णागोदावरीयोर्मध्यप्रदेशे अस्मिन् समस्तदेवता ब्राह्मणहरिहरगुरुसन्निधौ वर्तमानव्यवहारिकचन्द्रमानेन प्रभवादिषष्टिवत्सरमध्ये श्री विश्वावसुनाम संवत्सरे उत्तरायणे ग्रीष्मऋतौ आषाढमासे शुक्लपक्षे प्रतिपत्तिथौ बृहस्पतिवासरे शुभनक्षत्रे आर्द्रा उपरि पुनर्वसु नक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषणविशिष्टायां शुभतिथौ श्रीमान् श्रीमतः अस्मिन् अस्य यजमानस्य श्रीमान् श्रीमतः गार्ग्यगोत्रोद्भवस्य आश्लेषा नक्षत्रे चतुर्थचरणे कर्काटकरासो तुलालग्ने जातस्य वेङ्कटसूर्यनागपवनकुमारशर्मनामधेयस्य मम धर्मवती समेतोऽहं गार्ग्यगोत्रोद्भवस्य वेङ्कटसूर्यनागपवनकुमारशर्मनामधेयस्य धर्मवती उमासूर्य आश्लेषा नक्षत्रे द्वितीयचरणे कर्काटकरासो धनुर्लग्ने जातवत्याः उमासूर्यलतानामधेयत्याः मम सहकुटुम्बानां चिरञ्जीविनः कृत्तिका नक्षत्रे प्रथमचरणे मेषराशो वृश्चिकलग्ने जातस्य वेङ्कटसूर्य नृसिंहकार्तिकेयमन्युरिन्द्रनामधेयस्य मम कुमार्याः धनिष्ठा नक्षत्रे द्वितीयचरणे मकरराशो सिंहलग्ने जातवत्याः सहस्रनारायणी मन्युर्वाणी नामधेयत्याः चिरञ्जीविनः अखण्डमेधो जननसिद्ध्यर्थम् अस्य यजमानस्य हिरणामऋषिगोत्रोद्भवस्य चिक्का भार्गवनामधेयस्य सधर्मत्याः सौभाग्यवत्याः भव्यतुलसीनामधेयत्याः दम्पत्योः आयुर्वर्चो यशोबलाभिवृद्ध्यर्थम् अस्य यजमानस्य